ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदन्तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत। त एकदा तु मुनयः प्रातर्हुतहुताशनाः सत्कृतं सूतमासीनं पप्रच्छुरिदमादृताः। ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि तान्युत। यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूतपरावरविदो विदुः। वेत्थत्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् ब्रूयुस्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत। तत्र तत्राञ्जसायुष्मान् भवता यद्विनिश्चितम् पुंसामेकान्ततः श्रेयस्तन्नः शंसितुमर्हसि। प्रायेणाल्पायुषो मर्त्याः कलावस्मिन्युगे जनाः मन्दाः सुमन्दमतयो मन्दभाग्या ह्युपद्रुताः। भूरीणि भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया। ब्रूहि भद्राय भूतानां येनात्माशु प्रसीदति। सूत जानासि भद्रन्ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया। तन्नः शुश्रूषमाणानामर्हस्यङ्गानुवर्णितुम् यस्यावतारो भूतानां क्षेमाय विभवाय च। आपन्नः संसृतिं घोरां यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यं बिभेति स्वयं भवः। यत्पादसंश्रयाः सूतमुनयः प्रशमायनाः सद्यः पुनन्त्युपस्पृष्टाः स्वर्धुनीवानुसेवया। को वा भगवतस्तस्य पुण्यश्लोकेड्यकर्मणः शुद्धिकामो न शृणुयाद्यशः कलिमलापहम्। तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि नः श्रद्दधानानां लीलया दधतः कलाः। अथाख्याहि हरेर्धीमन्नवतारकथाः शुभाः लीलाविदधतः स्वैरमीश्वरस्यात्ममायया। वयं तु न वितृप्याम उत्तमश्लोकविक्रमैः यच्छृण्वतां रसज्ञानां स्वादु स्वादुपदे पदे। कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः। कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सक्षणा हरेः। त्वन्नः सन्दर्शितो धात्रा दुस्तरन्निस्तितीर्षताम् कलिं सत्त्वहरं पुंसां कर्णधार इवार्णवम्। ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मकर्मणि स्वाङ्काष्ठामधुनोपेते धर्मः कं शरणं गतः। इति सम्प्रश्नसम्पृष्टो विप्राणां रौमहर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव।
पुत्रेति तन्मयतया तरवोऽपि नेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यन्तं व्याससूनुमुपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो ग्रन्थमुदीरये। मुनयः साधुपृष्टोऽहं भवद्भिर्लोकमङ्गलम् यत्कृतः कृष्णसम्प्रश्नो येनात्माशु प्रसीदति। स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहैतुक्यव्यवहिता ययात्माशु प्रसीदति। वासुदेवे भगवति भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं च यदहैतुकम्। धर्मस्वनुष्ठितः पुंसां विश्वक्सेन कथाश्रयां नोत्पादयेद्यदि रतिं श्रम एव हि केवलम्। धर्मस्य ह्यापवर्ग्यस्य नार्थोऽर्थायेह कल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः। कामस्य नेन्द्रियप्रीतिर्लाभो जीवति यावता जीवस्या तत्त्वजिज्ञासोर्नार्थो यश्चेह कर्मभिः। वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ञानमद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्द्यते। सत्तामात्रं तु यत्किञ्चित् सदसच्चाविशेषणम् उभाभ्यां भाष्यते साक्षात् भगवान् केवलस्मृतः। तच्छ्रद्दधाना मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतिगृहीतया। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। यदनुध्यायिनो युक्ताः कर्मग्रन्थिनिबन्धनम् छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्। शुश्रूषोः श्रद्दधानस्य वासुदेवकथारतिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात्। शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विधुनोति सुहृत्सताम्। नष्टप्रायेष्वभद्रेषु नित्यं भागवतसेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्ठिकी। तदा रजस्तमो भावाः कामलोभादयश्च ये चेत एतैरनाविद्धं स्थितं सत्त्वे प्रसीदति। एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते। भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवति कुर्वन्त्यात्मप्रसादनीम्। सत्त्वं रजस्तम इति प्रकृतेर्गुणास्तैर्युक्तः परः पुरुष एव इहास्य धत्ते। स्थित्यादये हरिविरिञ्च हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनौ नृणां स्युः। पार्थिवाद्दारुणो धूमस्तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनम्। भेजिरे मुनयोथाग्रे भगवन्तमधोक्षजम् सत्त्वं विशुद्धं क्षेमाय कल्पते नेतराविह। मुमुक्षवो घोरमूढान् हित्वा भूतपतीनथ नारायणकलाः शान्ता भजन्ति ह्यनसूयवः। रजस्तमः प्रकृतयः समशीलान् भजन्ति वै पितृभूतप्रजेशादीन् श्रियैश्वर्यप्रजेप्सवः। वासुदेवपरा वेदा वासुदेवपरा मखाः
वासुदेवपरा योगा वासुदेवपराः क्रियाः वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स एवेदं ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासौ गुणमय्या गुणो विभुः तया विलसितेष्वेषु गुणेषु गुणवानिव अन्तः प्रविष्ट आभाति विज्ञानेन विजृम्भितः यथा व्यवहितो वह्निर्दारुष्वेकस्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियादिभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयन्नेष सत्त्वेन लोकान् वैलोकभावनः लीलावतारानुगतस्तिर्यन्नरसुरादिषु सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलमादौ लोकसिसृक्षया यस्याम्भसि शयानस्य योगनिद्रां वितन्वतः नाभिह्रदाम्बुजादासीद्ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितम् पश्यन्त्यदो रूपमदभ्रचक्षुषः सहस्रपादोरुभुजाननाद्भुतम् सहस्रमूर्धश्रवणाक्षिनासिकं सहस्रमौल्यं वरकुण्डलोल्लसत् एतन्नानावताराणान्निधानं बीजमव्ययम् यस्यांशांशेन सृज्यन्ते देवतिर्यन्नरादयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचारदुश्चरं ब्रह्मा ब्रह्मचर्यमखण्डितम् द्वितीयं तु भवायास्य रसातलगतां महीम् उद्धरिष्यन्नुपादत्तयज्ञेशः सौकरं वपुः तृतीयं ऋषिसर्गं वै देवर्षित्वमुपेत्य सः तन्त्रं सात्वतमाचष्टनैष्कर्म्यं कर्मणां यतः तुर्यं धर्मकलासर्गः नरनारायणावृषि भूत्वात्मोपशमोपेतमकरोद्दुश्चरन्तपः पञ्चमः कपिलो नाम सिद्धेशः कालविप्लुतम् प्रोवाचासुरये साङ्ख्यं तत्त्वग्रामविनिर्णयम् षष्ठमत्रेरपत्यत्वं वृतः प्राप्तो नसूयया आन्वीक्षिकीमलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकुत्यां रुचेर्यज्ञोऽभ्यजायत स यामाद्यैः सुरगणैरपात्स्वायम्भुवान्तरम् अष्टमो मेरुदेव्यां तु नाभेर्जातौरुक्रमः दर्शयन्वर्त्मधीराणां सर्वाश्रमनमस्कृतम् ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुग्धवानो एष धीर्विप्रास्तेनायं च उषत्तमः रूपं स जगृहे मात्स्यं चाक्षुषान्तरसंप्लवे नाव्यारोप्यमहीमय्यामपाद्वैवस्वतं मनुम् सुरासुराणामुदधिं मथ्नतां मन्दराचलम् दध्रे कमठरूपेण पृष्ठ एकादशं विदुः धान्वन्तरं द्वादशमन्त्रयोदशममेव च पाययत्सुधामन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं बिभ्रद्दैत्येन्द्रमूर्जितम् ददारकरजैरूरावेरकान् कटकृद्यथा पञ्चदशं वामनकं कृत्वा गादध्वरं बलेः पदत्रयं याचमानः प्रत्यादित्सुस्त्रिविष्टपम् अवतारे षोडशमे यच्छन् ब्रह्मद्रुहो नृपान् त्रिस्सप्तकृत्वः कुपितो निःक्षत्रामकरोन्महीम् ततः सप्तदशे जातः सत्यवत्यां पराशरात् चक्रे वेदतरोः शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया
समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परम्। 19विंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवानहरद्भरम्। ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषाम् बुद्धो नाम्ना जिनसुतः कीकटेषु भविष्यति। अथासौ युगसन्ध्यायां दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्की जगत्पतिः। अवताराह्यसङ्ख्येया हरेः सत्त्वनिधेर्द्विजाः यथा विदासिनः कुल्याः सरसस्युः सहस्रशः। ऋषयो मनवो देवा मनुपुत्रा महौजसः कलाः सर्वे हरेरेव सप्रजापतयः स्मृताः। एते स्वांशकलाः पुंसः कृष्णस्तु भगवान् स्वयम्। इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे। जन्मगुह्यं भगवतो य एवं प्रयतो नरः सायं प्रातर्गृणन् भक्त्या दुःखग्रामाद्विमुच्यते। एतद्रूपं भगवतो ह्यरूपस्य चिदात्मनः मायागुणैर्विरचितं महदादिभिरात्मनि। यथा नभसि मेघौघारेणुर्वा पार्थिवो निले एवं द्रष्टरिदृश्यत्वमारोपितमबुद्धिभिः। अतः परं यदव्यक्तमव्यूढगुणबृंहितम् अदृष्टाश्रुतवस्तुत्वात् स जीवो यः पुनर्भवः। यत्रेमे सदसद्रूपे प्रतिषिद्धे स्वसंविदा अविद्ययात्मनि कृते इति तद्ब्रह्मदर्शनम्। यद्येषोपरता देवी माया वैशारदी मतिः सम्पन्न एवेति विदुर्महिं निस्वे महीयते। एवं जन्मानि कर्माणि ह्यकर्तुरजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृत्पतेः। स वा इदं विश्वममोघलीलसृजत्यवत्यत्ति न सज्जतेऽस्मिन्। भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकं जिघ्रति षड्गुणेशः। न चास्य कश्चिन्निपुणं विधातुरवैति जन्तुः कुमनीष ऊतिम्। नामानि रूपाणि मनोवचोभिः सन्तन्वतो नटचर्यामिवाज्ञः। स वेदधातुः पदवीं पदस्य दुरन्तवीर्यस्य रथाङ्गपाणेः। यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम्। थेह धन्या भगवन्त इत्थं यद्वासुदेवेऽखिललोकनाथे कुर्वन्ति सर्वात्मक आत्मभावेन यत्र भूयः परिवर्त उग्रः। इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषिः। निःश्रेयसाय लोकस्य धन्यं स्वस्त्ययनं महत् तदिदं ग्राहयामास सुतमात्मवतां वरम्। सर्ववेदेतिहासानां सारं सारं समुद्धृतम् स तु संश्रावयामास महाराजं परीक्षितम्। प्रायोपविष्टं गङ्गायां परीतं परमर्षिभिः तस्य कीर्तयतो विप्राराजर्षेर्भूरितेजसः। अहं चाध्यगमं तत्र निविष्टस्तदनुग्रहात् सोऽहं वः श्रावयिष्यामि यथाधीतं यथामति। कृष्णे स्वधामोपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशां पुंसां पुराणार्को मुनोदितः। इति ब्रुवाणं संस्तूय मुनीनां दीर्घसत्रिणां वृद्धः कुलपतिः सूतं बह्वृचः शौनकोऽब्रवीत्। शौनक उवाच सूतसूतमहाभागवदनो वदतां वर कथां भागवतीं पुण्यां यामाह भगवान् शुकः। कस्मिन् युगे प्रवृत्तेयं स्थाने वा केन हेतुना कुतः सञ्चोदितः कृष्णः कृतवान् संहितां मुनिः। तस्य पुत्रो महायोगी समदृक् निर्विकल्पकः एकान्तगतिरुन्निद्रो गूढो मूढ इवेयते।
कथमालक्षितः पौरैः सम्प्राप्तः कुरुजाङ्गलम् उन्मत्तमूकजडवद्विचरन् गजसाह्वये कथं वा पाण्डवेयस्य राजर्षेर्मुनिना सह संवादः समभूत्तात यत्रैषा सात्वती श्रुतिः स गोदोहनमात्रं हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागस्तीर्थी कुरुवंस्तदाश्रमम् अभिमन्युसुतं सूतप्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यं कर्माणि च गृणीहिनः स सम्राट् कस्य वा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टो गङ्गायामनादृत्याधिराट्श्रियम् नमन्ति यत्पादनिकेतमात्मनः शिवाय चानीय धनानि शत्रवः कथं स धीरः श्रियमङ्गदुस्त्यजामि येष चोत्स्नष्टुमहोसहासुभिः शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ परां श्रियं मुमोच निर्विद्य कुतः कलेवरम् तत्सर्वन्नः समाचक्ष्वपृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत्र छान्दसात् सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगी वासव्यां कलया हरेः स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचिः विविक्त एक आसीन उदिते रविमण्डले परावरज्ञः सरुषिः कालेनाव्यक्तरं हसा युगधर्मव्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम् अश्रद्धधानान् निस्सत्त्वान् दुर्मेधान् ह्रसितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यद्दध्यौ चिरममोघदृक् चातुर्होत्रं कर्मशुद्धिं प्रजानां वीक्ष्य वैदिकम् व्यदधाद्यज्ञसन्तत्यै वेदमेकं चतुर्विधम् ऋग्यजुस्सामाथर्वाख्या वेदाश्चत्वार उद्धृताः इतिहासपुराणं च पञ्चमो वेद उच्यते तत्रर्ग्वेदधरः पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषान्ततः अथर्वाङ्गिरसामासीत् सुमन्तुर्वारुणो मुनिः इतिहासपुराणानां पितामेरो महर्षणः तत एव ऋषयो वेदं स्वं स्वं व्यस्यन्ननेकधा शिष्यैः प्रशिष्यैस्तच्छिष्यैर्वेदास्ते शाखिनो भवन् त एव वेदा दुर्मेधैर्धार्यन्ते पुरुषैर्यथा एवं चकार भगवान् व्यासः कृपणवत्सलः स्त्रीशूद्रद्विजबन्धूनां त्रयीनः श्रुतिगोचरा कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजाः सर्वात्मकेनापि यदा नातुष्यदृदयं ततः नातिप्रसन्नहृदयः सरस्वत्यास्तटे शुचौ वितर्कयन् विविक्तस्थ इदं चोवाच धर्मवित् धृतव्रतेन हि मया छन्दांसि गुरवोऽग्नयः मानिता निर्व्यलीकेन गृहीतं चानुशासनम् भारतव्यपदेशेन ह्याम्नायार्थः प्रदर्शितः दृश्यते यत्र धर्मादिस्त्रीशूद्रादिभिरप्युत अथापि बत मे दैह्यो ह्यात्मा चैवात्मना विभुः असम्पन्न इवा भाति ब्रह्मवर्चस्वि सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानान्त एव ह्यच्युतप्रियाः तस्यैवं खिन्नमात्मानं मन्यमानस्य खिद्यतः कृष्णस्य नारदोऽभ्यागादाश्रमं प्रागुदाहृतम्
तमभिज्ञाय सहसा प्रत्युत्थायागतं मुनिम् पूजयामास विधिवन्नारदं सुरपूजितम्। सूत उवाच अथ तं सुखमासीन उपासीनं बृहच्छ्रवाः देवर्षिः प्राह विप्रर्षिं वीणापाणिस्मयन्निव। नारद उवाच पाराशर्यमहाभागभवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा। जिज्ञासितं सुसम्पन्नमपि ते महदद्भुतम् कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितम्। जिज्ञासितमधीतं च ब्रह्म यत्तत्सनातनम् तथापि शोचस्यात्मानमकृतार्थ इव प्रभो। व्यास उवाच अस्त्येव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे। तन्मूलमव्यक्तमगाधबोधं पृच्छामहे त्वात्मभवात्मभूतम्। स वै भवान् वेद समस्तगुह्यमुपासितो यः पुरुषः पुराणः। परावरेशो मनसैव विश्वं सृजत्यवत्यत्तिगुणैरसङ्गः। त्वं पर्यटन्नर्क इव त्रिलोकीमन्तश्चरो वायुरिवात्मसाक्षी। परावरे ब्रह्मणि धर्मतो व्रतैस्नातस्य मे न्यूनमलं विचक्ष्व। नारद उवाच भवतानुदितप्रायं यशो भगवतो मलं येनैवासौ न तुष्येत मन्ये तद्दर्शनङ्खिलम्। यथा धर्मादयो ह्यर्था मुनिवर्यानुवर्णिताः न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं न गृणीत कर्हिचित् तद्वायसन्तीर्थमुशन्ति मानसा न यत्र हंसान्यपतन्मिमङ्क्षया। स वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि। नामान्यनन्तस्य यशोऽङ्कितानि शृण्वन्ति गायन्ति गृणन्ति साधवः। नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनम्। कुतः पुनः शश्वतभद्रमीश्वरेण चार्पितं कर्म यदप्यकारणम्। अतो महाभागभवानमोघदृक्शुचिश्रवाः सत्यरतोद्धृतवतः उरुक्रमस्याखिलबन्धमुक्तये समाधिनानुस्मर यद्विचेष्टितम्। अतोऽन्यथा किञ्चन यद्विवक्षितं पृथग्दृशस्तत्कृतरूपनामभिः न कर्हिचित् क्वापि च दुःस्थिता मतिर्लभेत वाताहतनौरिवास्पदम्। जुगुप्सितं धर्मकृतेऽनुशासनं स्वभावरक्तस्य महान् व्यतिक्रमः। यद्वाक्यतो धर्म इतीतरस्थितो न मन्यते तस्य निवारणं जनः। विचक्षणोऽस्यार्हति वेदितुं विभोरनन्तपारस्य निवृत्तितः सुखम्। प्रवर्तमानस्य गुणैरनात्मनस्ततो भवान् दर्शय चेष्टितं विभोः। त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेर्भजन्नपक्वोऽथ पतेत्ततो यदि। यत्र क्व वा भद्रमभूदमुष्यको वार्थ आप्तो भजतां स्वधर्मम्। तस्यैव हेतोः प्रयतेत कोविदो न लभ्यते यद्भ्रमतामुपर्यधः। तल्लभ्यते दुःखवदन्यतः सुखं कालेन सर्वत्र गभीररंहसा। न वै जनो जातु कथञ्चन व्रजेन्मुकुन्दसेव्यन्यवदङ्गसंसृतिम्। स्मरन्मुकुन्दाङ्घ्युपगूहनं पुनर्विहातुमिच्छेन्नरसग्रही जनः। इदं हि विश्वं भगवानिवेतरो यतो जगत्स्थाननिरोधसम्भवः। तद्धि स्वयं वेद भवांस्तथापि प्रादेशमात्रं भवतः प्रदर्शितम्। त्वमात्मनात्मानमवैह्यमोघदृक्परस्य पुंसः परमात्मनः कलाम्। अजं प्रजातं जगतः शिवाय तन्महानुभावाभ्युदयोऽपि गण्यताम्। इदं हि पुंसस्तपसः श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धदत्तयोः। अविप्लुतोऽर्थः कविभिर्निरूपितो यदुत्तमश्लोकगुणानुवर्णनम्। अहं पुरातीतभवे भवं मुने दास्यास्तु कस्याश्चन वेदवादिनाम्।
निरूपितो बालक एव योगिनां शुश्रूषणे प्रावृषि निर्विवक्षताम् ते मय्यपेताखिलचापलेर्भके दान्ते यतक्रीडनकेऽनुवर्तिनि चक्रुः कृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयोऽल्पधारिणि उच्छिष्टलेपाननुमोदितौ द्विजैः सकृच्च भुञ्जे तदपास्तकिल्बिषः एवं प्रवृत्तस्य विशुद्धचेतसस्तद्धर्म एवाभिरुचिः प्रजायते तत्रान्वहं कृष्णकथाः प्रगायतामनुग्रहेणाशृणवं मनोहराः ताः श्रद्धया मेऽनुसवं विशृण्वतः प्रियश्रवस्याङ्गतदा भवन्मतिः तस्मिंस्तदा लब्धरुचेर्महामते प्रियश्रवस्य स्खलिता मतिर्मम ययाहमेतत्सदसत्स्वमायया पश्ये मयि ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृषिकावृतो हरेर्विशृण्वतो मेऽनुसवं यशोमलम् सङ्कीर्त्यमानं मुनिभिर्महात्मभिर्भक्तिः प्रवृत्तात्मरजस्तमोपः तस्यैवं मेऽनुरक्तस्य प्रश्रितस्य हतैनसः श्रद्धधानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानं गुह्यतमं यत्तत्साक्षाद्भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलाः येनैवाहं भगवतो वासुदेवस्य वेधसः मायानुभावमविदन्ते न गच्छन्ति तत्पदम् एतत्सुसूचितं ब्रह्मन् तापत्रयचिकित्सितम् यदीश्वरे भगवति कर्म ब्रह्मणि भावितम् आमयोऽयञ्च भूतानां जायते येन सुव्रत तदेव ह्यामयद्रव्यं तत्पुनातिचिकित्सितम् एवं नृणां क्रियायोगाः सर्वे संसृतिहेतवः त एवात्मविनाशाय कल्पन्ते कल्पिताः परे यदत्र क्रियते कर्म भगवत्परितोषणम् ज्ञानं यत्तदधीनं हि भक्तियोगसमन्वितम् कुर्वाणा यत्र कर्माणि भगवच्छिक्षया सकृत् गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च ॐ नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नायानिरुद्धाय नमः सङ्कर्षणाय च इति मूर्त्यभिधानेन मन्त्रमूर्तिममूर्तिकम् यजते यज्ञपुरुषं स सम्यग्दर्शनः पुमान् इमं स्वधर्मनियममवेत्यमदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशवः त्वमप्यदभ्रश्रुतविश्रुतं विभोः समाप्यते येन विदां बुभुत्सितम् प्रख्याहि दुःखैर्मुहुरर्दितात्मनां संक्लेशनिर्वाणमुशन्ति नान्यथा सूत उवाच एवं निशम्य भगवान् देवर्षेर्जन्म कर्म च भूयः पप्रच्छतं ब्रह्मन् व्यासः सत्यवतीसुतः व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिस्तव वर्तमानो वयस्याद्ये ततः किमकरोद्भवान् स्वायम्भुवकया वृत्त्या वर्तितन्ते परं वयः कथं वेदमुदस्राक्षीः काले प्राप्ते कलेवरम् प्राक्कल्पविषयामेतां स्मृतिन्ते सुरसत्तमा न ह्येव व्यवधात् काल एष सर्वनिराकृतिः नारद उवाच भिक्षुभिर्विप्रवसिते विज्ञानादेष्टृभिर्मम वर्तमानो वयस्याद्ये तत एतदकार्षम् एकात्मजा मे जननी योषिन्मूढा च किङ्करी मय्यात्मजेनन्यगतौ चक्रे स्नेहानुबन्धनम् सा स्वतन्त्रा न कल्यासीद्योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषा दारुमयी यथा अहं च तद्ब्रह्मकुल ऊशिवांस्तदपेक्षया दिग्देशकालव्युत्पन्नो बालकः पञ्चहायनः एकदा निर्गताङ्गेहाद्दुहन्तीन्निशिगां पथि
सर्पो दशत्पदास्पृष्टः कृपणाङ्कालचोदितः तदा तदहमीशस्य भक्तानां समभीप्सितम् अनुग्रहं मन्यमानः प्रातिष्ठन् दिशमुत्तराम् स्फीताञ्जनपदांस्तत्र पुरग्रामव्रजाकरान् खेटान् पट्टनवाटीश्च वनान्युपवनानि च विचित्रधातुचित्राद्रीनिभभग्नभुजद्रुमान् जलाशयांश्चिवजलान्नलिनीः सुरसेविताः चित्रस्वनैः पत्ररथैर्विभ्रमद्भ्रमरश्रियः नलवेणुशरस्तम्बकुशकीचकगह्वरम् एक एवातियातोऽहमद्राक्षं विपिनं महत् घोरं प्रतिभयाकारं व्यालोलूकशिवाजिरम् परिश्रान्तेन्द्रियात्माहं तृट्परीतो बुभुक्षितः स्नात्वा पीत्वा ह्रदे नद्या उपस्पृष्टो गतश्रमः तस्मिन्निर्मनुजेरण्ये पिप्पलोपस्थ आश्रितः आत्मनात्मानमात्मस्थं यथाश्रुतमचिन्तयम् स्वप्नो मायाग्रहशय्या जाग्रदाभास आत्मनः नामरूपक्रियावृत्तिः संविच्छास्त्रं परं पदम् नेन्द्रियार्थं च न स्वप्नं न सुप्तं न मनोरथम् न निरोधं चानुगच्छेच्चित्रं तद्भगवत्पदम् स एको भगवानग्रे क्रीडिष्यन्निदमात्मनः सृष्ट्वा विहृत्य तज्जग्ध्वा उदास्ते केवलः पुनः ध्यायतश्चरणाम्भोजं भावनिर्वृतचेतसः उत्कण्ठाश्रुकलाक्षस्य हृद्यासीन्मे शनैर्हरिः प्रेमातिभारनिर्भिन्नपुलकाङ्गोतिनिर्वृतः आनन्दसंप्लवे लीनो नापश्यमुभयं मुने रूपं भगवतो यत्तन्मनः कान्तं सुखावहम् अपश्यन् सहसोत्तस्थौ कैवल्याद्दुर्मना इव दिदृक्षुस्तदहं भूयः प्रणिधाय मनोहृदि वीक्षमाणोऽपि नापश्यमवितृप्त इवातुरः एवं यतन्तं विजने मामाह गोचरो गिराम् गम्भीरश्लक्ष्णया वाचा शुचः प्रशमयन्निव हन्तास्मिन् जन्मनि भवान्न मां द्रष्टुमिहार्हति अविपक्वकषायाणां दुर्दर्शोऽहं कुयोगिनाम् सकृद्यद्दर्शितं रूपमेतत्कामायते नघ मत्कामः शनकैः साधु सर्वान् मुञ्चति हृच्छ्रयान् सत्सेवया दीर्घया वै जाता मयि दृढा मतिः हित्वा वद्यमिमं लोकं गन्तामज्जनतामसि मतिर्मयि निबद्धेयन्न विपद्येत कर्हिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्त्वो परराम तन्महद्भूतं नभोलिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महतां महीयसे शीर्ष्णावनामं विदधेऽनुकम्पितः नामान्यनन्तस्य गतत्रपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यटं स्तुष्टमना गतस्पृहः कालं प्रतीक्षन्नपटो विमत्सरः एवं कृष्णमतेर्ब्रह्मन्न सक्तस्यामलात्मनः कालः प्रादुरभूत्काले तडित्सौदामिनी यथा एवं मयि प्रयुञ्जाने शुद्धां भागवतीं तनुं प्रारब्धकर्मनिर्वाणोऽन्यपतत्पाञ्चभौतिकः कल्पान्त इदमादाय शयानेऽम्भस्युदन्वतः शिशयिष्णोरनुप्राणं विवेशान्तरहं विभोः सहस्रयुगपर्यन्त उत्थायेदं शिसृक्षतः मरीचिमिश्रा ऋषयः प्राणोभ्योऽहं च जज्ञिरे अन्तर्बहिश्च लोकां स्त्रीन् पर्येम्यस्कन्दितव्रतः अनुग्रहान् महाविष्णोरविघातगतिः क्वचित् देवदत्तामिमां वीणां स्वरब्रह्मविभूषिताम् मूर्छयित्वा हरिकथां गायमानश्चराम्यहम् प्रगायतश्च वीर्याणि तीर्थपादः प्रियश्रवाः
आहूत इव मे शीघ्रं दर्शनं याति चेतसि एतदातुरचित्तानां मात्रा स्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनम् यमादिभिर्या एकपथैः कामलो बहतो मुहुः मुकुन्दसेवया यद्वत्तथात्माद्धा न शाम्यति सर्वं तदिदमाख्यातं यत्पृष्टोऽहं त्वया नघ जन्मकर्मरहस्यं मे भवतश्चात्मतोषणम् सूत उवाच एवं सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्र्य वीणां रणयन्ययौ यादृच्छिको यतिः अहो देवर्षिर्धन्योऽयं यः कीर्तिं शार्गधन्वनः गायन्माध्व्या गिरा तन्त्र्या रमयत्यातुरं जगत् शौनक उवाच निर्गते नारदे सूत भगवान् बादरायणः श्रुतवांस्तदभिप्रेतं ततः किमकरोद्विभुः सूत उवाच ब्रह्मनद्याः सरस्वत्या आश्रमः पश्चिमे तटे शम्याप्रास इति प्रोक्तऋषीणां सत्रवर्धनः तस्मिन् ऋष्याश्रमे व्यासो बदरीषण्डमण्डिते आसीनोप उपस्पृश्य प्रणिदध्यौ मनश्चिरम् भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत्पुरुषं पूर्णं मायाञ्च तदपाश्रयाम् यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकम् परोऽपि मनुतेऽनर्थं तत्कृतं चाभिपद्यते अनर्थोपशमं साक्षात् भक्तियोगमधोक्षजे लोकस्याजानतो विद्वांश्चक्रे सात्वतसंहिताम् यस्यां वै श्रूयमाणायां कृष्णे परमपूरुषे भक्तिरुत्पद्यते पुंसां शोकमोहभयापहा ससंहितां भागवतीं कृत्वानुक्रम्य चात्मजम् शुकमध्यापयामास निवृत्तिनिरतं मुनिम् शौनक उवाच स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेतामात्मारामः समभ्यसत् आत्मारामाश्च मुनयो निर्ग्राह्या अप्युरुक्रमे कुर्वन्त्यहैतुकीं भक्तिमित्थं भूतगुणो हरिः हरेर्गुणाक्षिप्तमतिर्भगवान् बादरायणिः अध्यगान्महदाख्यानं नित्यं विष्णुजनप्रियम् परीक्षितोऽथ राजर्षेः जन्मकर्मविलापनम् संस्थाञ्च पाण्डुपुत्राणां वक्ष्ये कृष्णकथोदयाम् यदा मृधे कौरवपाण्डवानां वीरेष्वथो वीरगतिं गतेषु वृकोदरा विद्धगदाभिमर्शभग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तुः प्रियं द्रौणिरिति स्म पश्यन् कृष्णासुतानां स्वपतां शिरांसि अपाहरद्विप्रियमेतदस्य जुगुप्सितं कर्म विगर्हयन्ती माता शिशूनान्निधनं सुतानान्निशम्य घोरं परितप्यमाना तदा रुदद्बाष्पकलाकुलाक्षी तां सान्त्वयन्नाह किरीटमाली तन्माशुचस्ते प्रमृजाशु भद्रे यद्ब्रह्मबन्धोः शिर आततायिनः गाण्डीवमुक्तैर्विशिखैरुपाहरे त्वाक्रम्य यत्स्नास्यसि नेत्रजैर्जलैः इति प्रियां वल्गुविचित्रजल्पैः ससान्त्वयित्वाच्युतमित्रसूतः अभ्यद्रवद्दंशित उग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन तमापतन्तं स विलोक्य दूरात् कुमारहोद्विग्नमना रथेन पराद्रवत्प्राणपरीप्सुरुर्व्यां यावद्गमं रुद्रभयाद्यथार्किः यदा शरणमात्मनमैक्षतः श्रान्तवाहनम् अस्त्रं ब्रह्मशिरोमेन आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं सन्दधेऽस्त्रं समाहितः अजानन्नपि संहारं प्राणकृच्छ्र उपस्थिते ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशम्
प्राप तत्तदभिप्रेक्ष्य विष्णुञ्जिष्णुरुवाचः। अर्जुन उवाच कृष्ण कृष्ण महाभागभक्तानामभयङ्कर त्वमेको दह्यमानानामपवर्गोऽसि संसृतेः। त्वमाद्यः पुरुषः साक्षादीश्वरः प्रकृतेः परः मायां व्युदस्य चिच्छक्त्या कैवल्ये स्थित आत्मनि। स एव जीवलोकस्य मायामोहितचेतसः विधित्सु स्वेन वीर्येण श्रेयो धर्मादिलक्षणम्। तथा यञ्चावतारस्ते भुवो भारजिहीर्षया स्वानाञ्चानन्यभावानामनुध्यानाय चासकृत्। किमिदं स्वित्कुतो वेति देवदेव न वेद्म्यहम् सर्वतोमुखमायाति तेजः परमदारुणम्। श्रीभगवानुवाच वेत्थेदन्द्रोणपुत्रस्य ब्राह्ममस्त्रं प्रदर्शितम् नैवासौ वेदसंहारं प्राणबाध उपास्थिते। न ह्यस्यान्यतमं किञ्चिदस्त्रं प्रत्यवकर्षणम् जह्यस्त्रतेज उन्नद्धमस्त्रज्ञो ह्यस्त्रतेजसा। सूत उवाच श्रुत्वा भगवता प्रोक्तं फल्गुनः परवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मं ब्राह्माय संदधे। संहत्यान्योन्यमुभयोस्तेजसी शरसंवृते आवृत्य रोदसी खञ्च ववृधातेर्कवह्निवत्। दृष्ट्वास्त्रतेजस्तु तयोस्त्रील्लोकान् प्रदहन्महत्। दह्यमानाः प्रजाः सर्वाः सांवर्तकममं सत। प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तम् मतं च वासुदेवस्य सञ्जहारार्जुनोद्वयम्। तथा आसाद्य तरसा दारुणं गौतमीसुतं बबन्धामर्षतां राक्षः पशुं रशनया यथा। शिबिराय निनीशन्तं रज्ज्वा बद्ध्वा रिपुं बलात् प्राहार्जुनं प्रकुपितो भगवानम्बुजे क्षणः। मैनं पार्थार्हसि त्रातुं ब्रह्यबन्धुमिमं जहि योऽसावनागसः सुप्तानवधीन् निशिबालकान्। मत्तं प्रमत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडम् प्रपन्नं विरथं भीतं न रिपुं हन्ति धर्मवित्। स्वप्राणान् यः परप्राणैः प्रपुष्णात्यघृणः खलः तद्वधस्तस्य हि श्रेयः यद्दोषाद्यात्यधः पुमान्। प्रतिश्रुतं च भवता पाञ्चाल्यै शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः। तदसौ वध्यतां पाप आतताय्यात्मबन्धुः भर्तुश्च विप्रियं वीरकृतवान् कुलपांसनः। एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः नैच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनं महान्। अथोपेत्यस्वशिबिरं गोविन्दप्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्या आत्मजान् हतान्। तथा हृतं पशुवत्पाशबद्धमवाङ्मुखं कर्मजुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोः सुतं वामस्वभावा कृपया ननाम। उवाचासहन्त्यस्य बन्धनानयनं सती मुच्यतां मुच्यतामेष ब्राह्यणो नितरां गुरुः। सरहस्यो धनुर्वेदः सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात्। स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगाद्वीरसूः कृपी। तद्धर्मज्ञमहाभागभवद्भिः कौरवङ्कुलम् वृजिनन्नर्हति प्राप्तुं पूज्यं वन्द्यमभीक्ष्णशः। मारोदीदस्य जननी गौतमी पतिदेवता यथाहं मृतवत्सार्ता रोदिम्यश्रुमुखी मुहुः। यैस्कोपितं ब्रह्मकुलं राजन्यैरकृतात्मभिः तत्कुलं प्रदहत्याशु सानुबन्धं शुचार्पितम्। सूत उवाच
धर्म्यन्याय्यं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञाः प्रत्यनन्दद्वचो द्विजाः नकुलः सहदेवश्च युयुधानो धनञ्जयः भगवान् देवकीपुत्रो ये चान्ये याश्च योषितः तत्राहामर्षितो भीमः तस्य श्रेयान्वधः स्मृतः न भर्तुरात्मनश्चार्थे यो हंसुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्यवदनं सख्युरिदमाह हसन्निव श्रीभगवान् उवाच ब्रह्मबन्धुर्न हन्तव्य आततायीवधार्हणः मयैवोभयमाम्नातं परिपाह्यनुशासनम् कुरु प्रतिश्रुतं सत्यं यत्तत् सान्त्वयता प्रियाम् प्रियञ्च भीमसेनस्य पाञ्चाल्यै मह्यमेव च सूत उवाच अर्जुनः सहसाज्ञाय हरेर्हार्दमथासिना मणिञ्जहारमूर्धन्यं द्विजस्य सह मूर्धजम् विमुच्य रशनाबद्धं बालहत्याहतप्रभम् तेजसा मणिना हीनं शिबिरान्निरवापयत् बन्धनं द्रविणादानं स्थानान्निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः सूत उवाच पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानां मृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् अथो निशामयामास कृष्णायै भगवान् पुरा पतितायाः पादमूले रुदन्त्या यत्प्रतिश्रुतम् पश्य राज्ञरिदारांस्ते रुदतो मुक्तमूर्धजान् आलिङ्ग्य स्वपतीन् भीमगदा भग्नोरुवक्षसः अथ ते सम्परेतानां स्वानामुदकमिच्छताम् दातुं सकृष्णा गङ्गायां पुरस्कृत्य ययुस्त्रियः ते निनीयोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्जरजः पूतसरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजम् गान्धारीं पुत्रशोकार्तां पृथां कृष्णां च माधवः सान्त्वयामास मुनिभिर्हतपुत्राञ्छुचार्पितान् भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियाम् घातयित्वा सतो राज्ञाः कचस्पर्शहतायुषः साधयित्वा जातशत्रोः स्वाराज्यङ्कितवैर्हृतम् याजयित्वाश्वमेधैस्तन्त्रिभिरुत्तमकल्पकैः तद्यशः पावनं दिक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च शैने योद्धवसंयुतः द्वैपायनादिभिर्विप्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रथमास्थितः उपलेभेऽभिधावन्तीमुत्तरां भयविह्वलाम् उत्तरा उवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वदभयं पश्ये यत्र मृत्युः परस्परम् अभिद्रवति मामीश शरस्तप्तायसो विभो कामं दहतु मान्नाथ मामे गर्भो निपात्यताम् सूत उवाच उपधार्यवचस्तस्या भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणेरस्त्रमबुध्यत तर्ह्येवाथ भृगुश्रेष्ठपाण्डवाः पञ्चसायकान् आत्मनोऽभिमुखान् दीप्तानालक्ष्यास्त्राण्युपाददुः व्यसनं वीक्ष्य तत्तेषाम् अनन्यविषयात्मनाम् सुदर्शनेन स्वास्त्रेण स्वानां रक्षां व्यधाद्विभुः अन्तस्थः सर्वभूतानामात्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भं वैराट्याः कुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमोघं चाप्रतिक्रियम् वैष्णवन्तेज आसाद्य समशां यद्भृगूद्वः
मामंस्थाह्येतदाश्चर्यं सर्वाश्चर्यमयेच्युते य इदं मायया देव्या सृजत्यवतिहन्त्यजः ब्रह्मतेजो विनिर्मुक्तैरात्मजैः सह कृष्णया प्रयाणाभिमुखं कृष्णमिदमाह पृथा सती। पृथा उवाच नमस्ते पुरुषं त्वाद्यमीश्वरं प्रकृतेः परम् अलक्ष्यं सर्वभावानामन्तर्बहिरपि ध्रुवम् मायायवनिकाच्छन्नो मया धोक्षजमर्त्यया न लक्ष्यसे मूढदृशा नटो नाट्यचरो यथा तथा परमहंसानां मुनीनाममलात्मनाम् भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यथा हृषीकेशखलेन देवकी कंसेन रुद्धाति चिरं शुचार्पिता विमोहिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विशान्महाग्नेः पुरुषाददंशनादसत्सभायाः वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विपदः सन्तु नः शश्वत्तत्र तत्र जगत्पते भवतो दर्शनं यत्स्यादपुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिरेधमानमदः पुमान् नार्ह इत्यभिधातुं वै त्वामकिञ्चन गोचरम् नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मारामाय शान्ताय कैवल्यपतये नमः। मन्ये त्वां कालमीशानमनादिनिधनं परम् समञ्चरन्तं सर्वत्र भूतानां यन्मिथः कलिः न वेद कश्चिद्भगवं चिकीर्षितं तवेहमानस्य नृणां विडम्बनम् न यस्य कश्चिद्दयितोऽस्ति कर्हि चिद्वेष्यश्च यस्मिन् विषमा मतिर्नृणाम् जन्मकर्म च विश्वात्मन्नजस्याकर्तुरात्मनः तिर्यन्नृपशुयादस्सु तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृतागसिदामतावद्याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रं विनम्य भयभावनया स्थितस्य सा मां विमोहयति भीरपि यं बिभेति केचिदाहुरजञ्जातं पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नाव इवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमाना नाम विद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृणन्त्यभीक्नशः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकं भवप्रवाहो परमं पदाम्बुजम् अप्यद्यनस्त्वं स्वकृते हितः प्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषान्न चान्यद्भवतः पदाम्बुजात्परायणं राजसुयोजितां हसाम् ते वयन्नामरूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि हृषीकाणामिवेशितुः नेयं शोभिष्यते तत्र यथेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदाः स्फृद्धाः सुपक्वौषधिवीरुधः वनाद्रिनद्युदन्वन्तो ह्येधन्ते तव वीक्षिताः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमं छिन्दिध्रुवं पाण्डुषु वृष्णिषु त्वयि मेऽनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दद्धा गङ्गे वौघमुदन्वती
श्रीकृष्ण कृष्ण सखवृष्णिवृषावनिधृग्राजन्यवंशदहनामरवन्द्यवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिलगुरो भगवन्नमस्ते। सूत उवाच पृथयेत्थं कलपदैः परिगीताखिलोदयः मन्दं जहास वैकुण्ठो मोहयन्योगमायया तां बाढमित्युपामन्त्र्य प्रविश्य गजसाह्वयम् स्त्रियश्च स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः। सूत उवाच व्यासाद्यैरीश्वरेहाज्ञैः कृष्णेनाद्भुतकर्मणा प्रबोधितोऽपीतिहासैस्नाबुध्यत शुचार्पितः आह राजा धर्मसुतश्चिन्तयन् सुहृदां वधम् प्राकृतेनात्मना विप्राः स्नेहमोहवशं गतः अहो मे पश्यताज्ञानं हृदि रूढं दुरात्मनः पारक्यस्यैव देहस्य बह्व्यो मे क्षौहिणीर्हताः न मे स्यान्निरयान्मोक्षो ह्यपि वर्षायुतायुतैः बालद्विजसुहृन्मित्रपितृभ्रातृगुरुद्रुहः नैनो राज्ञः प्रजाभर्तुर्धर्मो युद्धे वधोद्विषाम् इति मे न तु बोधाय कल्पते शाश्वतं वचः स्त्रीणां मद्धतबन्धूनां द्रोहो योऽसाविहान्वितः कर्मभिर्हयमेधीयैर्नाहं कल्यो व्यपोहितुम् यथा पङ्केन पङ्काम्भः सुरया वासुराकृतम् भूतहत्यान् तथैवैतान्न यज्ञो मार्ष्टुमर्हति। सूत उवाच तिभीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विशसनं प्रायाद्यत्र देवं व्रतोपतत् तदा तद्भ्रातरः सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्राः व्यासधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन स धनञ्जयः स तैर्व्यरोचत नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरम् प्रणेमुः पाण्डवाः भीष्मं सानुगाः सहचक्रिणः तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम् पर्वतो नारदो धौम्यः भगवान् बादरायणः बृहदश्वो भरद्वाजः स शिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदस्त्रितो गृत्समदोषितः कक्षीवान् गौतमोत्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभाग उपलभ्य वसूत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरम् हृदि स्थं पूजयामास माययोपात्तविग्रहम् पाण्डुपुत्रान् उपासीनान् प्रश्रयप्रेमसन्नतान् अभ्याचष्टानुरागाश्रैरन्धीभूतेन चक्षुषा। भीष्म उवाच अहो कष्टमहोऽन्याय्यं यद्यूयन् धर्मनन्दन जीवितुं नार्हथ क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थिते तिरथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती यथा सर्वं कालकृतं मन्ये भवतां च यदप्रियम् सकालो यद्वशे लोको वायोरिव घनावलिः यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णो स्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विपत् न ह्यस्य कर्हिचिद्राजन् पुमान् वेदविधित्सितम् यद्विजिज्ञासया युक्ताः मुह्यन्ति कवयोऽपि हि तस्माज्जगद्दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो नाथा नाथ पाहि प्रजाः प्रभो
एष वै भगवान् साक्षादाद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति वृष्णिषु। अस्यानुभावं भगवान् वेद गुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृप। यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौहृदादथ सारथिम्। सर्वात्मनः समदृशो ह्यद्वयस्यानहं कृतेः तत्कृतं मतिवैषम्यन्निरवद्यस्य न क्वचित्। तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितम् यन्मे सूंस्त्यजतः साक्षात् कृष्णो दर्शनमागतः। भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजं कलेवरं योगी मुच्यते कामकर्मभिः। सदेवदेवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहम्। प्रसन्नः सारुणलोचनोल्लसन्मुखाम्बुजोध्यानपथश्चतुर्भुजः। सूत उवाच युधिष्ठिरस्तदाकर्ण्यशयानं शरपञ्जरे अपृच्छद्विविधान् धर्मान् ऋषीणामनुशृण्वताम्। पुरुषस्वभावविहितान्यथा वर्णं यथाश्रमम् वैराग्यरागोपाधिभ्यामाम्नातो भयलक्षणान्। दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः। धर्मार्थकाममोक्षांश्च सहोपायान्यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित्। धर्मान् प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योर्वाञ्छितस्तूत्तरायणः। तदोपसंहृत्य गिरं सहस्रणीर्विमुक्तसङ्गं मन आदिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते मीलितदृग्व्यधारयन्। विशुद्धया धारणया धुता शुभस्तदीक्षयैवाशु गतायुधव्यथः। निवृत्तसर्वेन्द्रियवृत्तिविभ्रमस्तुष्टावजल्पं विसृजन् जनार्दनम्। भीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि। स्वसुख उपगते क्वचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाहः। त्रिभुवनकमनन्तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवद्या। युधितुरगरजो विधूम्रविध्यत्कचलुलितश्रमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमानत्वचि विलसत्कवचेस्तु कृष्ण आत्मा। सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथन्निवेश्य स्थितवति परसैनिकायुरक्ष्णा हृतवति पार्थसखेरतिर्ममास्तु। व्यवसितपृतनामुखन्निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यश्चरणरतिः परमस्य तस्य मेस्तु। स्वनियममपहाय मत्प्रतिज्ञामृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाद्बलाग्रे हरिरिव हन्तुमिभङ्गतोत्तरीयः। शितविशिखहतो विशीर्णदंसः क्षतजपरिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थं स भवतु मे भगवान्मुदे मुकुन्दः। विजयरथकुटुम्ब आत्ततोत्रे धृतहयरश्मिजितश्रमे क्षणीये भगवतिरतिरस्तु मे मुमूर्षोर्यमिह निरीक्ष्य हता गतास्वरूपम्। ललितगतिविलासवल्गुहासप्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगुः किल यस्य गोपवध्वः। मुनिगणनृपवर्यसङ्कुलेऽन्तः सदसि युधिष्ठिरराजसूय येषाम् अर्हणमभिपेद ईक्षणीयो मम दृशिगोचर एष आविरात्मा। तमिममहमजं शरीरभाजां हृदि हृदि विष्ठितमात्मकल्पितानां
प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः क्षितिभरमवरोपितुं कुरूणां श्वसन इवासृजदक्षवंशवह्निम् तमिममजमनुव्रतार्तिहाङ्घ्रिं हृदि परिरभ्य जहामि मर्त्यनीडम् सूत उवाच कृष्ण एवं भगवति मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीव दिनात्यये तत्र दुन्दुभयो नेदुस्देवगन्धर्वनादिताः शशंसुः साधवो ब्रह्मन् खात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परेतस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा स कृष्णो गजसाह्वयम् पितरं सान्त्वयामास गान्धारीं च तपस्विनीम् पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः